श्री गणेशाय नमः। अथ त्रयोदशोऽध्यायः। सनत्कुमार उवाच तपस्तपतियोरन्ये पुण्यमूलफलाशन योधिते दृच मे काम हि फलं स्यात् समं मुने श्रुतेरधयनात् पुण्यं यदापनोति द्विजोत्तमः तद्यापनत् शापि द्विगुणं फलमश्नतु शनुते जगधता निरालोकं जायते शशिभास्करं वीणा तथा पुराणं अध्येयं समान्मुने सदा तप्यमानं सदा ज्ञाना निर्ययोऽपि शास्त्रतः सम्बोधयति लोकं तं तस्मात् पूज्य पुराङ्गः सर्वेषामुचैव पात्राणां मध्ये श्रेष्ठ पुराणविद् पत्नात् त्रायते यस्मात् समात् पात्रमुदाहतं मध्यभूर्धि न कर्तव्या पुराङ्गे कदाचन पुराङ्ग्य सर्ववेता ब्रह्मा विष्णु हरो गुरु धनं धान्य हिरण्यं च वांससि विविधानि च देयं पुराणविज्ञाय परत्रेह च शर्मणे यो ददाति महाप्रीत्या पुराणज्ञाय सज्ञनः पात्राय शुभवस्तूनि स याति परमां गतिम् महिं गाववासन्यन्द नांश गजान् श्वांश शोभनान् यः प्रयच्छति पात्राय तस्य पुण्यफलं शृणु अशायन सर्वकामांश परत्रेह च जन्मनि अश्वमेधमखस्यापि सफलं लभते पुमान् महिं ददाति यसत्स्मे कृष्टाम फलवती शुभां सतायति वेवश्यान्दश पूर्वान्द शापरान् इह भुक्त्वाखिलान् कामन्नन्ते दिव्यशरीरवान् विमानेन च दिव्येन शिवलोकं स गच्छति न यज्ञैस्तुष्टिमायान्ति देवा प्रोष्णकैरपि वल्लिभिः पुष्पपूजाभिः यथा पुस्तकवाचने शम्भोर्यातनेयस्तु कारयेधमपुस्तकं विष्णोर्कस्य कस्यापि शृणु तस्यापि तत्फलम् राजसूयाश्वमेधानां फलमाप्नोति मानवः सूर्यलोकं च भित्पाशु ब्रह्मलोकं स गच्छति स्थित्वा कल्पशतान्यत्र राजा भवति भूतले भुङ्गकते निष्कण्ठकं भोगानात्र कार्यविचारणा अश्वमेधसहस्रस्य यत्फलं समुदाहतं तत्फलं संवाप्नोति देवाग्रेजो जपं चरेत् इतिहासपुराणाभ्यां शम्भोरायत्ने शुभे नानयत प्रीतिकरं शम्भोस्तथान् येषां दिवोकसाम् तस्मात् सर्वे प्रयत्नेन कार्यपुस्तकवाचनं तथास्य श्रवणं प्रेम्णा सर्वकामफलप्रदम् पुराणश्रवणात् शम्भो निष्पापो जायते नरः भुक्त्वा भोगन सुविपुला शिवलोकमाप्नुयात् राजसूयेन यत् पुण्यमग्निष्ठोषोत्
मशतेन च तत्पुण्यं लभते शम्भो कथाश्रवणमात्रतः सर्वतीर्थावगाहेन गवाम कोटिप्रदान्तः तत्फलं लभते शम्भो कथाश्रवणतो मुने ये शृण्वन्ति कथां शम्भो सदा भुवन् पावनीं ते मनुष्या न मन्तव्या रुद्र एव न संशय शृण्वतां शिवस्वकृति सामकीर्तयतां च तां पादाम्बुजर्जास्येव तीर्थानि मुन्यो विदु गन्तुनिश्येष्यन्स सानं ये विद्वाचन्ति देहिना कथामपौराणिकी शैवी भक्त्या शृण्वन्तु ते सदा कथामपौराणिकी श्रोतुं यद् सदा भवेत् नियतात्मा प्रतिदिनं शृणुयाद्वा मुहूर्तकम् यदि प्रतिदिनं श्रोतुमशक्तो मानवो भवेत् पूर्णमासादिषु मुने शृणुयाच्छाङ्करी कथां शैवी कथामहि शृण्वान् पुरुषो हि मुनीश्वर स निस्तरति संसारं दत्त्वा कर्म महाटवीं कथामशेवि मुहूर्त वा तदद्वै वाषणं च वा ये शृण्वन्ति नरा भक्त्या न तेषां दुर्गति भवेत् यत्पुण्यं सर्वदानेषु सर्वयज्ञेषु वा मुने शम्भो पुराणश्रवणात् तत्फलं निष्फलं भवेत् विशेषतः खलु व्यास पुराणश्रवणादृते परो धर्मो न पुंसां हि मुक्तिध्यानपरस्मृत पुराणश्रवणं शम्भो नाम संकीर्तन तथा कल्पद्रुमफलं रम्यं मनुष्याणां न संशय कल कलो दुर्मधसां पुंसा धर्मचारो जिजाता तमनां हिताय विदधे शम्भो पुराणाख्यं सुधारसम् एको जरामरस्य स्याद्वे पिबेनेवामृतं पुमान् शम्भो कथामृतापाना तकुल्मेवा जरामरम् या गति पुण्यशीलानां यजीवना च तपस्विनां सा गति सहसा तात पुराणश्रवणात् खलु ज्ञानावासित्यदान सयादोगशास्त्रनियतन्तः अध्येतव्यानि पुराणं शास्त्रं श्रोतव्यमेव च पापं सङ्गष्यते नित्यं धर्मश्चैव विवर्धते पुराणश्रवणात् ज्ञानी न संसारं प्रपद्यते अत एव पुराणी श्रोतव्यानि प्रयतन्तः धर्मार्थकामलाभाय मोक्षमार्गपत्ये तथा यज्ञदानस्तपोभिस्तु यत्फलं तीर्थसेवया तत्फलं संवाप्नोति पुराणश्रवणा नर न भवेयुः पुराणानि धर्ममार्गे शरणानि तु यद्धत्र यद्व्रतिस्थाता गोत्र पार्थिकी कथां षट्त्रिंश पुराणां मध्ये पयेकं शृणोति य पठेद्वा भक्तियुक्तस्तु स मुक्तो नात्र संशय अन्यो न दृष्ट सुखदो हि मार्ग पुराणमार्गो हि सदा वरिष्ठः
शास्त्रं विना सर्वमिदं न भाति सूर्येण हीना इव जीवलोका इति श्रीशिवमहापुराणे पञ्चम्यां उमासंहितायां पुराणमाहात्म्यवर्णनं नाम त्रयोदशोऽध्यायः। ॐ नमः शिवाय। शिवजी सदा सहाय। ओम नमः शिवाय। गुरुजी सदा सहाय। जय गुरु जी की।